इयम् आकाशवाणी सम्प्रति वार्ताः श्रूयन्ताम्। प्रवाचकः पुनीत त्रिपाठी। आदौ मुख्यवार्ताः। ब्राजीलस्य रियो डी जेनेरियो नगरे सतत विकास ऊर्जा संक्रमणस्य प्रथमसत्रस्य आरम्भः किञ्चित् कालानन्तरम् एव भविष्यति। प्रधानमन्त्री मोदी वैश्विक नेतृभिः सह मेलनं चर्चां परिचर्चां च कृतवान्। कीर स्टारमर इत्यनेन आगामि वर्षस्य आरम्भे भारतेन सह FTA इति मुक्तव्यापारे स्थगितवार्ता पुनः आरम्भस्य घोषणां कृतवान्। झारखण्ड महाराष्ट्रयोः श्वः आयोक्ष्यमाणाय विधानसभा निर्वाचनाय सर्वाः सज्जताः सम्पूरिताः। दिल्ली सर्वकारेण केन्द्रेण आग्रहः कृतः यत् सः राजधान्यां कृत्रिमवृष्ट्याः अनुमतिं प्रददातु। अपि च केन्द्रीय गृहमन्त्री अमितशाहः अद्य गुजरातस्य गान्धीनगरे 50तमम् अखिल भारतीय आरक्षि विज्ञान सम्मेलनस्य उद्घाटनं कृतवान्। अथ वार्ताः विस्तरेण। प्रधानमन्त्री नरेन्द्र मोदी उक्तवान् वैश्विक संघर्षेण वैश्विक दक्षिणं संकटान् सम्मुखीकुर्वन्नस्ति। प्रधानमन्त्रिणा ब्राजीलदेशस्य रियो डी जेनेरियो नगरे G20 शिखर सम्मेलनं सम्बोधयता वैश्विक दक्षिणस्य दुर्दशायाः विषयेभ्यः बलं प्रदत्तम्। सः वैश्विक संघर्षाणां खाद्य ईंधन उर्वरकाणां च आपूर्तिं प्रति दुष्प्रभावं प्रकाशितवान्। G20 संघटनम् एतेषां राष्ट्राणां समाह्वानानां प्राथमिकतां दद्यात् इति आग्रहं कृतवान्। सामाजिक समावेशस्य विषये एकं सत्रं सम्बोधयन् श्रीमोदी वैश्विक दक्षिणे वैश्विक संघर्षाणाम् असमानुपातिक प्रभावम् अपि प्रकाशितवान्। शिखर सम्मेलने निर्धनता विभुक्षयोः च निवारणाय वैश्विक एकरूपतायाः आरम्भः अभवत्, यस्य समर्थनं 80 राष्ट्रैः कृतम्। G20 शिखर सम्मेलनस्य प्रथमे दिने क्षुधा निर्धनता इत्येतयोः वैश्विक संयुतेः वैश्विक शासन संस्थासु परिष्कारस्य च विषये सफल सत्राणाम् आयोजनं जातम्। तत्रैव अस्मिन् सम्मेलने नैकाः द्विपक्षीय समागमाः अपि आयोजिताः, येषु प्रधानमन्त्री श्रीमोदी भागं भजितवान्। प्रथमे दिने आयोजितेषु द्विपक्षीयोपवेशनेषु UK, नॉर्वे, इंडोनेशिया, इटली, फ्रांस देशानां राष्ट्रप्रमुखाः सम्मिलिताः आसन्। उपवेशने व्यापारस्य, रक्षायाः, पर्यटनस्य च अन्येषां केषाञ्चन विषयाणां यथा AI, हरितोर्जा, अन्तरिक्ष इत्यादीनां विषये सहकार्याणाम् उपरि चर्चा जाता। एतत् स्थायि विकासः, जलवायु परिवर्तनस्य, वैश्विक स्वास्थ्यस्य, आर्थिक पुनरुत्थानस्य, बहुपक्षीयतायाः भविष्यस्य च इत्यादीनां विषयेषु विस्तृतपरिधिषु केन्द्रितमस्ति। प्रधानमन्त्रिणा घोषितं यत् ब्रिटेन इत्यत्र 2 नूतनौ वाणिज्यदूतावासौ उद्घाटितौ भविष्यतः। द्वितीये दिवसे सदस्याः द्वयोः शत्रयोः सतत विकास ऊर्जा संक्रमणम् इत्यस्य द्वितीये सत्रे भागं भजिष्यन्ति, तथा च डिजिटल मूल संरचनयोः विषये चर्चां करिष्यन्ति। प्रधानमन्त्री श्रीमोदी सतत विकास ऊर्जा संक्रमणयोः च सत्रं सम्बोधयिष्यति, यतोहि IBSA इंडिया, ब्राजील, साउथ अफ्रीका संयुतेः सदस्याः अपि अस्मिन् वर्षे ट्रोइका इत्यस्य भागाः सन्ति। अतः अपेक्षास्ति यत् एतानि राष्ट्राणि IBSA इत्यस्यान्तर्गतं सामूहिक विषयेषु चर्चां कर्तुं शिखर सम्मेलनावधौ मिलितुं शक्नुवन्ति। अपि च द्वितीये दिने अपि नैकाः द्विपक्षीय कार्यक्रमाः भविष्यन्ति इति। संस्कृतवार्तायाः संस्करणमिदम् इदानीम् आकाशवाणीतः प्रसार्यते। सममेव कार्यक्रमोऽयम् आकाशवाण्याः अन्तर्जालपटले www.newsonair.gov.in इत्यत्र अथ न्यूज़ ऑन AIR चलदूरभाषीय तन्त्रांशे अपि उपलब्धो भविष्यति। केन्द्रीय गृहमन्त्री अमितशाह अद्य गुजरातस्य गान्धीनगरे 50तमम् अखिल भारतीय आरक्षि विज्ञान सम्मेलनस्य उद्घाटनं कृतवान्। अस्य आयोजनस्य आयोजनम् आरक्षि अनुसन्धान विकास विभागेन तथा च राष्ट्रिय रक्षा शक्ति विश्वविद्यालयेन संयुक्तरूपेण कृतम्। उद्घाटनसत्रं सम्बोधयन् गृहमन्त्री विगतेषु 50 वर्षेषु भारते महत्वपूर्ण परिवर्तनानि प्रकाशितवान्।
येन हि वैश्विक गतिशीलतापि प्रभाविता। एतेषां परिवर्तनानां कारणात् आरक्षिबलस्य प्रकृतौ कार्ये च परिवर्तनस्य आवश्यकता अभवत् इति सः बोधितवान्। श्री शाह अवदत् यत् विगत 10 वर्षेषु देशे अत्यन्तं संघर्षयुतेषु क्षेत्रेषु हिंसायाः न्यूनीकरणे उल्लेखनीय सफलता प्राप्ता। सः जम्मूकश्मीरं पूर्वोत्तरं नक्सलवादेन प्रभावितक्षेत्रेषु च विद्रोहेण प्रभावितेषु क्षेत्रेषु हिंसायां 70% न्यूनतायाः उल्लेखं कृतवान्। 3 क्षेत्र बहुत डिस्टर्ब माने जाते थे, कश्मीर, उत्तर पूर्व और नक्सलवाद पीड़ित क्षेत्र। ये तीनों क्षेत्र में हमने सुरक्षा स्थिति में काफी सुधार किया है। विगत 10 साल के आंकड़े और इसके आगे के 10 साल के आंकड़ों का तुलनात्मक अभ्यास करें तो लगभग 70% हिंसा हम कम करने में सफल हुए और इसके लिए ढेर सारे लोगों ने मनोयोग के साथ सरकार के उद्देश्यों को सफल करने में काम किया। ब्राजीलस्य रियो डी जेनेरियो नगरे G20 शिखर सम्मेलन अवधौ प्रधानमन्त्री मोदी वैश्विक नेतृभिः सह मेलनं चर्चां परिचर्चां च कृतवान्। प्रधानमन्त्री अद्य सामाजिक सञ्जालीय माध्यमेषु स्वचर्चा विवरणं प्रकाशितवान्। सः मिस्रदेशस्य राष्ट्रपतिना अब्देल फत्ताह अल सीसी इत्यमुना दक्षिण कोरियायाः राष्ट्रपतिना यूम सुक येओल इत्यनेन यूरोपीय आयोगस्य अध्यक्षेण उर्सुला वान डेर लेयेन इत्यनेन च सह स्वस्य मेलनं प्रकाशितवान्। यूरोपीय संघस्य अध्यक्षेण सह उपवेशनस्य अनन्तरं प्रधानमन्त्री अवदत् यत् भारतं वैश्विकहिताय यूरोपीय संघेन सह मिलित्वा यथावदेव कार्यं करिष्यति। भारत इंडोनेशिया देशयोः कूटनीतिक सम्बन्धानां 75 वर्षाणां पूर्त्यवसरे इंडोनेशिया देशस्य राष्ट्रपतिना प्रोबोवो सुबियांतो इत्यनेन सह मेलनं कृत्वा प्रधानमन्त्रिणा वाणिज्ये, स्वास्थ्य सेवायां, सुरक्षायां च सम्बन्धान् इतोपि संवर्धनाय चर्चा कृता। अपरत्र पुर्तगाल देशीयेन प्रधानमन्त्रिणा लुइस मोंटेनेग्रो इत्यनेन सह वार्ता नवीकरणीय ऊर्जा, हरित हाइड्रोजन, रक्षा सहकार्यादि विषयेषु केन्द्रिता आसीत्। प्रधानमन्त्री ब्रिटिश प्रधानमन्त्रिणा कीर स्टार्मर इत्यनेन सह अपि मेलनं कृतवान्। उभौ नेतारौ प्रथमवारं मिलितवन्तौ। उभयोः मध्ये अर्थव्यवस्था, व्यापार, नवीन उदयमान प्रौद्योगिकी इत्यादीनां विषये ध्यानं दत्त्वा भारत यूके व्यापक रणनीतिक सहभागित्वं सुदृढं कर्तुं स्वप्रतिबद्धतां पुनः पुष्टिं कृतवन्तौ। ब्रिटेनस्य प्रधानमन्त्री कीर स्टार्मरः आगामि वर्षस्य आरम्भे भारतेन सह FTA इति मुक्तव्यापारे स्थगितवार्ता पुनः आरम्भस्य घोषणां कृतवान्। उभौ नेतारौ शीघ्रमेव मुक्तव्यापारस्य पुनः आरम्भस्य वार्तायां च महत्त्वं रेखाङ्कितवन्तौ। फ्रांस देशस्य राष्ट्रपतिना इमैनुअल मैक्रों इत्यनेन सह प्रधानमन्त्रिणः उपवेशनम् अन्तरिक्ष ऊर्जा, AI इत्यादिषु सम्भाव्य क्षेत्रेषु केन्द्रितम् आसीत्। प्रधानमन्त्री फ्रांस देशे आगामिनः AI एक्शन इत्यस्य शिखर सम्मेलनस्य आयोजनार्थं राष्ट्रपति मैक्रोन इत्यस्य स्वागतं कृतवान्। झारखण्ड महाराष्ट्रयोः श्वः आयोक्ष्यमाणाय विधानसभा निर्वाचनाय सर्वाः सज्जताः सम्पूरिताः। झारखण्डे विधानसभा निर्वाचनस्य द्वितीये चरणे 38 निर्वाचनासनेषु मतदानं भविष्यति। तत्रैव महाराष्ट्रस्य च सर्वेषु 88,200 निर्वाचनासनेषु एकस्मिन्नेव चरणे मतदानं भविष्यति। दिल्ली सर्वकारेण केन्द्रेण आग्रहः कृतः यत् सः राष्ट्रिय राजधान्यां कृत्रिमवृष्ट्याः अनुमतिं प्रददातु, येन तीव्र वायुप्रदूषण संकटस्य निवारणं भवेत्। दिल्ल्याः पर्यावरण मन्त्रिणा गोपाल रायेण केन्द्रीय पर्यावरण मन्त्रिणं भूपेन्द्र यादवं प्रति पत्रं लिखित्वा वायुप्रदूषण विषये आपत्समागमस्य अनुरोधः कृतः। भारतीय अंतरिक्ष अनुसंधान संघटनेन इसरो इत्यनेन गतरात्रौ अमेरिकादेशस्य केप कानावेराल नगरात् स्पेस एक्स संस्थायाः फाल्कन 9 प्रक्षेपयानेन स्वस्य परिष्कृततमं संचार उपग्रहं GSAT-20 इति सफलतया प्रेषितम् इति वार्ताः।